ऋषिरग्नो ब्राह्मणेशोर्यया इन्द्रया देवी सुभगा जजाना साना गन्वर्चसा संविदाना या राजन्ये दुन्दुभावायतायाम् अश्वस्य क्रल्ये पुरुषस्य मायो इन्द्रया देवी सुभगा जजाना सा नागन्वर्चसा संविदाना या हस्तिनि द्वीपिनि या हिरण्ये त्विषिरश्वेषु पुरुषेषु गोषु इन्द्रया देवी सुभगा जजाना सा नागन्वर्चसा संविदाना रथे अक्षेषु वृषभस्य वाजे आते पर्जन्ये वरुणस्य सुष्मे इन्द्रया देवी सुभगा जजाना सा नागन्वर्चसा संविदाना राडसि विराडसि सम्राडसि स्वराडसि इन्द्राय त्वा तेजस्व ते तेजस्वन्दग्रश्रीणामि इन्द्राय त्वौजस्व तवोजस्वन्दग्रश्रीणामि इन्द्राय त्वा पयस्व ते पयस्वन्दग्रश्रीणामि इन्द्राय त्वा युष्मत आयुष्मन्दग्रश्रीणामि तेजोऽसि तत्ते प्रयच्छामि तेजस्वदस्तु मे मुखम् तेजस्वच्छिरो अस्तु मे तेजस्वाद्विश्वतः प्रत्यङ् तेजसा सन्ति प्रद्धिमा ओजोऽसि तत्ते प्रयच्छामि ओजस्वदस्तु मे मुखम् ओजस्वच्छिरो अस्तु मे ओजस्वान् विश्वतः प्रत्यङ् ओजसा संविप्रद्धिमा पयोऽसि तत्ते प्रयच्छामि पयस्वदस्तु मे मुखम् पयस्वच्छिरो अस्तु मे पयस्वान् विश्वतः प्रत्यङ् पयसा संविप्रद्धिमा आयुरसि तत्ते प्रयच्छामि आयुष्मदस्तु मे मुखम् आयुष्मच्छिरो अस्तु मे आयुष्मान् विश्वतः प्रत्यङ् आयुषा संविप्रद्धिमा इममग्न आयुषे वर्चसे कृधि प्रियगोरेतो वरुण सोमराजन् माते वास्मा अदिते शर्म यच्छ विश्वे देवा जरदष्ट्यर्यथा सत् आयुरसि विश्वायुरसि सर्वायुरसि सर्वमायुरसि यतो वातो मनोजवाः
सुरतः क्षरन्ति सिन्धवः तासां त्वा सर्वासाम् रुचा अभिषिञ्चामि वर्चसा समोहना सोम इवास्यदाभ्यः अग्निरिव विश्वतः प्रत्यङ्गम् सूर्य इव ज्योतिषा विभुः अपायो द्रवणे रसः तमहमस्मामुष्यायणाय तेजसे ब्रह्मवर्चसाय गृह्णामि अपायवोर्मौरसः तमहमस्मामुष्यायणाय ओजसे वीर्याय गृह्णामि अपायो मध्यवोरसः तमहमस्मामुष्यायणाय पुष्ट्यै प्रजननाय गृह्णामि अपायो यज्ञयोरसः तमहमस्मामुष्यायणाय आयुषे दीर्घायुत्वाय गृह्णामि विमिमे पापयस्वते देवानां धेनुगुं सुखकामनपस्फुरन्ते इन्द्रः सोमं पिबतु क्षेमो अस्तु नः श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणे तटे रमया रममाणाय वेङ्कटेशाय मङ्गलम् మంచి ముహూర్తమున శ్రీమంతులిద్దరు Oh.
బలపుల సొలపుల వసంత వేళ ఇది బలపుల సొలపుల వసంత వేళ ఇది బలపుల సొలపుల ಸ್ಮರಣೆ ಒಂದೇ ಸಾಲದೆ
स्मरणे उंदे जानदे गोविंदना स्मरणे उंदे जानदे गोविंदना स्मरणे उंदे जालदे गोविंदना नाम उंदे जालदे बारंगायन नालिगेयली सदा
श्री
Oh.